षष्टितमः सर्गः। तस्मिन् हते राक्षससैन्यपाले प्लवङ्गमानां वृषभेण युद्धे भीमायुधं सागरवेगतुल्यं विदुद्रुवे राक्षसराजसैन्यम् गत्वा तु रक्षोऽधिपतेः शशंसुः सेनापतिं पावकसूनुशस्तम् तच्चापि तेषां वचनं निशम्य रक्षोऽधिपः क्रोधवशं जगाम संख्ये प्रहस्तं निहतं निशम्य क्रोधार्दितः शोकपरीतचेताः उवाच तान् राक्षसयूथमुख्यानिन्द्रो यथा निर्जरयूथमुख्यान् नावज्ञारिपवेकार्यायैरिन्द्रबलसादनः सूदितः सैन्यपालो मे सानुयात्रः सकुञ्जरः सोऽहं रिपुविनाशाय विजयाय विचारयन् स्वयमेव गमिष्यामि रणशीर्षं तदद्भुतम् अद्य तद्वानरानीकं रामं च सह लक्ष्मणम् निर्दहिष्यामि बाणौघैर्वनं दीप्तैरिवाग्निभिः अद्य सन्तर्पयिष्यामि पृथिवीं कपिशोणितैः स एव मुक्त्वा ज्वलनप्रकाशं रथं तुरङ्गोत्तमराजयुक्तम् प्रकाशमानं वपुषा ज्वलन्तं समारुरोहामरराजशत्रुः सशङ्खभेरीपणवप्रणादैरास्फोटितक्ष्वेडितसिंहनादैः पुण्यैस्तवैश्चापि सुपूज्यमानस्तदा ययौ राक्षसराजमुख्यः सशैलजीमूतनिकाशरूपैर्मांसाशनैः पावकदीप्तनेत्रैः बभौ वृतो राक्षसराजमुख्यो भूतैर्वृतो रुद्र इवामरेशः ततो नगर्याः सहसा महौजा निष्क्रम्य तद्वानरसैन्यमुग्रम् महार्णवाभ्रस्तनितं ददर्श समुद्यतं पादपशैलहस्तम् तद्राक्षसानीकमतिप्रचण्डमालोक्य रामो भुजगेन्द्रबाहुः विभीषणं शस्त्रभृतां वरिष्ठमुवाच सेनानुगतः पृथुश्रीः नानापताकाध्वजछत्रजुष्टं प्रासासि शूलायुधशस्त्रजुष्टम् कस्येदमक्षोभ्यमपीरुजुष्टं सैन्यं महेन्द्रोपमनागजुष्टम् ततस्तु रामस्य निशम्य वाक्यं विभीषणः शक्रसमानवीर्यः शशंस रामस्य बलप्रवेगं महात्मनां राक्षसपुङ्गवानाम् योऽसौ गजस्कन्धगतो महात्मानवोदितार्कोपमताम्रवक्त्रः सङ्कम्पयन्नागशिरोऽभ्युपैति ह्यकम्पनं त्वेनमवेहि राजन् योऽसौ रथस्थो मृगराजकेतुर्धुन्वन्धनुः शक्रधनुः प्रकाशम् करीव भात्युग्रविवृत्तदंष्ट्रः स इन्द्रजिन्नाम वरप्रधानः यश्चैष विन्ध्यास्तमहेन्द्रकल्पो धन्वीरथस्थोऽतिरथोऽतिवीरः विस्फारयंश्चापमतुल्यमानं नाम्नाधिकायोऽतिविवृद्धकायः योऽसो नवार्कोदितताम्रचक्षुरारुह्य घण्टानि नदप्रणादम् गजं खरं गर्जति वै महात्मा महोदरो नाम स एष वीरः योऽसो हयं काञ्चन चित्रभाण्डमारुह्य सन्ध्याभ्रगिरिप्रकाशम् प्रासं समुद्यम्य मरीचिनद्धं पिशाच एषोशनितुल्यवेगः यश्चैष शूलं निशितं प्रगृह्य विद्युत्प्रभं किङ्करवज्रवेगम् वृषेन्द्रमास्थाय शशिप्रकाशमायाति योऽसौ दृशिरायशस्वी असौ च जीमूतनिकाशरूपः कुम्भः पृथिव्यूढसुजातवक्षाः समाहितः पन्नगराजकेतुर्विस्फारयन् याति धनुर्विधुन्वन् यश्चैष जाम्बूनदवज्रजुष्टं दीप्तं सधूमं परिघं प्रगृह्य आयाति रक्षोबलकेतुभूतो योऽसौ निकुम्भोद्भुतघोरकर्मा यश्चैष चापासि शरौघजुष्टं पताकिनं पावकदीप्तरूपम् कथं समास्थाय विभात्युदग्रो नरान्तकोऽसौ नगशृङ्गयोधी यश्चैष नानाविधघोररूपैर्व्याघ्रोष्ट्रनागेन्द्रमृगाश्ववक्त्रैः भूतैर्वृतो भाति विवृत्तनेत्रैर्योऽसौ सुराणामपि
विदर्पहन्ता यत्रैतदिन्दुप्रतिमम् विभाति छत्रम् सितम् सूक्ष्मशलाकमग्र्यम् अत्रैष रक्षोऽधिपतिर्महात्मा भूतैर्वृतो रुद्र इवावभाति असौ किरीटी चलकुण्डलास्यो नगेन्द्रविन्ध्योपमभीमकायः महेन्द्र वैवस्वतदर्पहन्ता रक्षोऽधिपः सूर्य इवावभाति प्रत्युवाच ततो रामो विभीषणमरिन्दमः अहो दीप्तमहातेजा रावणो राक्षसेश्वरः आदित्य इव दुष्प्रेक्ष्यो रश्मिभिर्भाति रावणः न व्यक्तम् लक्षये ह्यस्य रूपम् तेजः समावृतम् देवदानववीराणाम् वपुर्नैवम् विधम् भवेत् यादृशम् राक्षसेन्द्रस्य वपुरेतद्विराजते सर्वे पर्वतसङ्काशाः सर्वे पर्वतयोधिनः सर्वे दीप्तायुधधरा योधास्तस्य महात्मनः विभाति रक्षो राजोऽसौ प्रदीप्तैर्भीमदर्शनैः भूतैः परिवृतस्तीक्ष्णैर्देहवद्भिरिवान्तकः दिष्ट्यायमद्य पापात्मा मम दृष्टिपथम् गतः अद्य क्रोधम् विमोक्ष्यामि सीताहरणसम्भवम् एवमुक्त्वा ततो रामो धनुरादाय वीर्यवान् लक्ष्मणानुचरस्तस्थौ समुद्धृत्य शरोत्तमम् ततः स रक्षोऽधिपतिर्महात्मा रक्षांसि तान्याह महाबलानि द्वारेषु चर्यागृहगोपुरेषु सुनिर्वृतास्तिष्ठत निर्विशङ्काः इहागतम् माम् सहितम् भवद्भिर्वनौकसश्छिद्रमिदम् विदित्वा शून्याम् पुरीम् दुष्प्रसहाम् प्रमथ्य प्रदर्शयेयुः सहसा समेताः विसर्जयित्वा सचिवांस्ततस्तान् गतेषु रक्षस्सु यथा नियोगम् व्यदारयत्वा नरसागरौघम् महाशशः पूर्णविवार्णवौघम् तमापतन्तम् सहसा समीक्ष्य दीप्तेषु चापम् युधि राक्षसेन्द्रम् महत्समुत्पाट्य महीधराग्रम् दुद्रावरक्षोऽधिपतिम् हरीशः तच्छैलशृङ्गम् बहुवृक्षसानम् प्रगृह्य चिक्षेप निशाचराय तमापतन्तम् सहसा समीक्ष्य चिच्छेदबाणैस्तपनीय पुङ्खैः तस्मिन् प्रवृद्धोत्तमसानुवृक्षे शृङ्गे विदीर्णे पतिते पृथिव्याम् महाहिकल्पम् शरमन्तकाभम् समादधे राक्षसलोकनाथः सतम् गृहीत्वा निरतुल्यवेगम् सविस्फुलिङ्गज्वलनप्रकाशम् बाणम् महेन्द्राशनितुल्यवेगम् चिक्षेप सुग्रीववधाय रुष्टः ससायको रावणबाहुमुक्तः शक्राशनिप्रख्य वपुः प्रकाशम् सुग्रीवमासाद्य बिभेदवेगात् गुहेरिताक्रौञ्चमिवोग्रशक्तिः ससायकार्तो विपरीतचेताः कूजन् पृथिव्यान्निपपातवीरः तम् वीक्ष्य भूमौ पतितम् विसञ्ज्ञम् नेतुः प्रहृष्टायुधि यातु धानाः ततो गवाक्षो गवयः सुषेणस्त्वथर्षभो ज्योतिमुखो नरश्च शैलान् समुत्पाट्य विवृद्धकायाः प्रदुद्रुहुस्तम् प्रति राक्षसेन्द्रम् तेषाम् प्रहारान् स चकारमोघान् रक्षोऽधिपो बाणशतैः शिताग्रैः तान् वानरेन्द्रानपि बाणजालैर्बिभेदजाम्बूनदचित्रपुङ्खैः ते वानरेन्द्रास्त्रिदशारिबाणैर्भिन्नानि पेतुर्भुवि भीमकायाः ततस्तु तद्वानरसैन्यमुग्रम् प्रच्छादयामास स बाणजालैः ते मध्यमानाः पतिताश्च वीरानानद्यमाना भयशल्यविद्धाः शाखामृगा रावणसायकार्ता जग्मुः शरण्यम् शरणम् स्मरामम् ततो महात्मा स धनुर्धनुष्मानादाय रामः सहसा जगाम तम् लक्ष्मणः प्राञ्जलिरभ्युपेत्य उवाच रामम् परमार्थयुक्तम् काममार्य सुपर्याप्तो वधायास्य दुरात्मनः विधमिष्याम्यहम् चैतमनुजानीहि माम् विभो तमब्रवीन्महातेजा रामः सत्यपराक्रमः गच्छ यत्र
रावणाश्चापि भवलक्ष्मणसंयुगे रावणो हि महावीर्यो रणेऽद्भुतपराक्रमः त्रैलोक्येनापि संक्रुद्धो दुष्प्रसह्यो न संशयः तस्य छिद्राणि मार्गस्वच्छिद्राणि च लक्षय चक्षुषा धनुषात्मानं गोपाय स्वसमाहितः राघवस्य वचः श्रुत्वा सम्परिष्वज्य पूज्य च अभिवाद्य च रामाय ययौ सौमित्रिराहवे स रावणं वारणहस्तबाहुं ददर्श भीमोद्यतदीप्तचापम् प्रच्छादयन्तं शरवृष्टिजालैस्तान् वानरान् भिन्नविकीर्णदेहान् तमालोक्य महातेजा हनूमान् मारुतात्मजः निवार्य शरजालानि विदुद्रावस रावणम् रथं तस्य समासाद्य बाहुमुद्यम्य दक्षिणम् त्रासयन् रावणं धीमान् हनूमान् वाक्यमब्रवीत् देवदानवगन्धर्वैर्यक्षैश्च सह राक्षसैः अवध्यत्वं त्वया प्राप्तं वानरेभ्यस्तु ते भयम् एष मे दक्षिणो बाहुः पञ्चशाखः समुद्यतः विधमिष्यति ते देहे भूतात्मानं चिरोषितम् श्रुत्वा हनूमतो वाक्यं रावणो भीमविक्रमः संरक्तनयनः क्रोधादिदं वचनमब्रवीत् क्षिप्रं प्रहर निःशङ्कं स्थिरां कीर्तिमवाप्नुहि ततस्त्वां ज्ञातविक्रान्तं नाशयिष्यामि वानर रावणस्य वचः श्रुत्वा वायुसूनुर्वचोऽब्रवीत् प्रहतं हि मया पूर्वमक्षन्तव सुतं स्मर एवमुक्तो महातेजा रावणो राक्षसेश्वरः आजघानानिलसुतं तलेनोरसि वीर्यवान् सतलाभिहतस्तेन चचाल च मुहुर्मुहुः स्थितो मुहूर्तं तेजस्वी स्थैर्यं कृत्वा महामतिः आजघान च संक्रुद्धस्थलेनैवामरद्विषम् ततः स तेनाभिहतो वानरेण महात्मना दशग्रीवः समाधूतो यथा भूमितले चलः सङ्ग्रामे तं तथा दृष्ट्वा रावणं तलताडितम् ऋषयो वानराः सिद्धाने दुर्देवाः सहासुरैः अथाश्वस्य महातेजा रावणो वाक्यमब्रवीत् साधु वानरवीर्येण श्लाघनीयोऽसि मे रिपुः रावणेनैव मुक्तस्तु मारुतिर्वाक्यमब्रवीत् धिगस्तु मम वीर्यस्य यत्त्वं जीवसि रावण सकृत्तु प्रहरेदानीं दुर्बुद्धे किं विकथसे ततस्त्वां मामको मुष्टिर्नयिष्यति यमक्षयम् ततो मारुतिवाक्येन कोपस्तस्य प्रजज्वले संरक्तनयनो यत्नान् मुष्टिमावृत्य दक्षिणम् पातयामास वेगेन वानरोरसि वीर्यवान् हनूमान् वक्षसि व्यूढे सञ्चचाल पुनः पुनः विह्वलन्तु तदा दृष्ट्वा हनूमन्तं महाबलम् रथेनातिरथः शीघ्रं नीलं प्रति समभ्यगात् राक्षसानामधिपतिर्दशग्रीवः प्रतापवान् पन्नगप्रतिमैर्भीमैः परमर्माभिभेदनैः शरैरादीपयामास नीलं हरिचमूपतिम् सशरोघसमायस्तो नीलो हरिचमूपतिः करेणैकेन शैलाग्रं रक्षोऽधिपतये सृजत् हनूमानपि तेजस्वी समाश्वस्तो महामनाः विप्रेक्षमाणो युद्धेऽप्सुः सरोषमिदमब्रवीत् नीलेन सह संयुक्तं रावणं राक्षसेश्वरम् अन्येन युध्यमानस्य न युक्तमभिधावनम् रावणोऽथ महातेजास्तं शृङ्गं सप्तभिः शरैः आजघान सुतीक्ष्णाग्रैस्तद्विकीर्णं पपातः तद्विकीर्णं गिरेः शृङ्गं दृष्ट्वा हरिचमूपतिः कालाग्निरिव जज्ज्वालकोपेन परवीरः सोऽश्वकर्णद्रुमाञ्छालांश्चूतांश्चापि सुपुष्पितान् अन्यांश्च विविधान् वृक्षान् नीलश्चिक्षेप संयुगे सतान् वृक्षान् समासाद्य प्रतिचिच्छेद रावणः अभ्यवर्षच्च घोरेण शरवर्षेण पावकिम् अभिवृष्टः शरौघेण मेघेनेव महाचलः ह्रस्वं कृत्वा ततो रूपं ध्वजाग्रे निपपातः
पावकात्मजमालोक्य ध्वजाग्रे समवस्थितम् जज्वाल रावणः क्रोधात् ततो नीलो ननाद च ध्वजाग्रे धनुषश्चाग्रे किरीटाग्रे च तम्भरिम् लक्ष्मणोऽथ हनूमांश्च रामश्चापि सुविस्मिताः रावणोऽपि महातेजः कपिलाघव विस्मितः अस्त्रमाहारयामास दीप्तमाग्नेयमद्भुतम् ततस्ते चुक्रुषुर्हृष्टा लब्धलक्षाः प्लवङ्गमाः नीललाघव सम्भ्रान्तम् दृष्ट्वा रावणमाहवे वानराणाम् च नादेन संरब्धो रावणस्तदा सम्भ्रमाविष्टहृदयो न किञ्चित् प्रत्यपद्यत आग्नेयेनापि संयुक्तम् गृहीत्वा रावणः शरम् ध्वजशीर्षस्थितम् नीलमुदैक्षत निशाचरः ततो ब्रवीन्महातेजा रावणो राक्षसेश्वरः कपेलाघवयुक्तोऽसि मायया परया सह जीवितम् खलु रक्षस्व यदि शक्तोऽसि वानर तानि तान्यात्मरूपाणि सृजसि त्वमनेकशः तथापि त्वाम् मया मुक्तः सायकोऽस्त्र प्रयोजितः जीवितम् परिरक्षन्तम् जीवितात् भ्रंशयिष्यति एवमुक्त्वा महाबाहु रावणो राक्षसेश्वरः सन्धाय बाणमस्त्रेण चमूपतिमताडयत् सोऽस्त्रमुक्तेन बाणेन नीलो वक्षसि ताडितः निर्दह्यमानः सहसा सपपातमहीतले पितृमाहात्म्य संयोगादात्मनश्चापि तेजसा चारुभ्यामपतद्भूमौ नतुप्राणैर्वियुज्यत विसञ्ज्ञम् वानरम् दृष्ट्वा दशग्रीवोरणोत्सुकः रथेनाम्बुदरादेन सौमित्रिमपि दुद्रुवे आसाद्यर्णमध्येतम् वारयित्वा स्थितोज्वरन् धनुर्विस्फारयामास राक्षसेन्द्रः प्रतापवान् तमाह सौमित्रिरदीन सत्त्वो विस्फारयन्तम् धनुरप्रमेयम् अवेहि मामद्य निशाचरेन्द्रणवानरांस्त्वम् प्रति योद्धुमर्हसि सदस्य वाक्यम् प्रतिपूर्णघोषम् श्याशब्दमुग्रम् च निशम्य राजा आसाद्य सौमित्रिमुपस्थितम् तम् रोषान्वितम् वाचमुवाच रक्षः दिष्ट्यासि मे राघव दृष्टिमार्गम् प्राप्तोऽन्तगामी विपरीत बुद्धिः अस्मिन् क्षणे यास्यसि मृत्युलोकम् संसाद्यमानो मम बाणजालैः तमाह सौमित्रिरविस्मयानो गर्जन्तमुद्धृत्तशिताग्रदंष्ट्रम् राजन्न गर्जन्ति महाप्रभावा विकत्थसे पापकृताम् वरिष्ठा जानामि वीर्यम् तव राक्षसेन्द्रबलम् प्रतापम् च पराक्रमम् च अवस्थितोऽहम् शरचापपाणिरागच्छ किम् मोघविकत्थनेन स एव मुक्तः कुपितः ससर्ज रक्षोऽधिपः सप्तशरान् सुपुङ्खान् तान् लक्ष्मणः काञ्चन चित्रपुङ्खैश्चिच्छेदबाणैर्निशिताग्रधारैः तान् प्रेक्षमाणः सहसा निकृत्तभोगानि वपन्नगेन्द्रान् लङ्केश्वरः क्रोधवशम् जगाम ससर्ज चान्यान् निशितान् पृषत्कान् स बाणवर्षम् तु ववर्षतीव्रम् रामानुजः कार्मुक सम्प्रयुक्तम् क्षुरार्धचन्द्रोत्तमकर्ण्यफल्लैः शरांश्च चिच्छेदन चक्षुषे च स बाणजालान्यपि तानि मोघानि पश्यंस्त्रिदशानि राजः विस्मये लक्ष्मणराघवेन पुनश्च बाणान् निशितान् मुमोच स लक्ष्मणश्चापि शितान् महेन्द्रतुल्योशनि भीमवेगान् सन्धाय चापे ज्वलनप्रकाशान् ससर्ज रक्षोऽधिपतेर्वधाय सतान् प्रचिच्छेद हि राक्षसेन्द्रश्चितान् चरान् लक्ष्मणमाजघान शरेण कालाग्निसमप्रभेण स्वयम्भुदत्तेन ललाटदेशे स लक्ष्मणो रावणसायकार्तश्च चालचापम् शिथिलम् प्रगृह्य पुनश्च संज्ञाम् प्रतिलभ्य कृच्छ्राच्चिच्छेद चापम् त्रिदशेन्द्रशत्रोः निकृत्त चापम् त्रिभिराजघानबाणैस्तदा दाशरथिश्चिताग्रैः ससायकार्तो विचचाल राजा गच्छाद्य संज्ञाम् पुनः
शरताडितश्च मेधार्द्रगात्रो रुधिरावसिक्तः जग्राह शक्तिम् स्वयमुग्रशक्तिः स्वयम्भुदत्ताम् युधि देवशत्रुः सताम् सधूमानलसन्निकाशाम् वित्रासनाम् संयति वानराणाम् चिक्षेप शक्तिम् तरसा ज्वलन्तीम् सौमित्रये राक्षसराष्ट्रनाथः तामापतन्तीम् भरतानुजोऽस्त्रैर्जघाणबाणैश्च हुताग्निकल्पैः तथापि सा तस्य विवेश शक्तिर्भुजान्तरम् दाशरथेर्विशालम् सशक्तिमान् शक्तिसमाहतः सज्जज्वालभूमौ स रघुप्रवीरः तम् विह्वलन्तम् सहसाभ्युपेत्य जग्राह राजा तरसा भुजाभ्याम् हिमवान् मन्दरो मेरुस्त्रैलोक्यम् वासहामरैः शक्यम् भुजाभ्यामुद्धर्तुम् न शक्यो भरतानुजः शक्त्या ब्राह्म्या तु सौमित्रिस्ताडितोऽपि स्तनान्तरे विष्णोरमीमांस्य भागमात्मानम् प्रत्यनुस्मरत् ततो दानवदर्पघ्नम् सौमित्रिम् देवकण्टकः तम् पीडयित्वा बाहुभ्यान्न प्रभुर्लङ्घने भवत् ततः क्रुद्धो वायुसुतो रावणम् समभिद्रवत् आजघानो रसि क्रुद्धो वज्रकल्पेन मुष्टिना तेन मुष्टिप्रहारेण रावणो राक्षसेश्वरः जानुभ्यामगवद्भूमौ चचाल च पपात च हास्यैश्च नेत्रैः श्रवणैः पपात रुधिरम् बहु विघूर्णमानो निश्चेष्टो रथोपस्थ उपाविशत् विसंज्ञो मूर्छितश्चासीन्न च स्थानम् समालभत विसंज्ञम् रावणम् दृष्ट्वा समरे भीमविक्रमम् ऋषयो वानराश्चैव नेदुर्देवाश्च सासुराः हनूमानथ तेजस्वी लक्ष्मणम् रावणार्दितम् आनयद्राघवाभ्याशम् बाहुभ्याम् परिगृह्यतम् वायुसूनोः सुहृत्वेन भक्त्या परमया च सः शत्रूणामप्यकम्प्योऽपि लघुत्वमगमत्कपेः तम् समुत्सृज्य सा शक्तिः सौमित्रिम् युधि निर्जितम् रावणस्य रथे तस्मिन् स्थानम् पुनरुपागमत् रावणोऽपि महातेजाः प्राप्य संज्ञाम् महाहवे आददे निशितान् बाणान् जग्राह च महद्धनुः आश्वस्तश्च विशल्यश्च लक्ष्मणः शत्रुसूदनः विष्णोर्भागममीमांस्यमात्मानम् प्रत्यनुस्मरन् निपातितमहावीराम् वानराणाम् महाचमूम् राघवस्तुरणे दृष्ट्वा रावणम् समभिद्रवत् अथैनमनुसङ्क्रम्य हनूमान् वाक्यमब्रवीत् मम पृष्ठम् समारुह्य राक्षसं शास्तुमर्हसि विष्णुर्यथा गरुत्पन्तमारुह्यामरवैरिणम् तच्छ्रुत्वा राघवो वाक्यम् वायुपुत्रेण भाषितम् अथारुरोह सहसा हनूमन्तम् महाकविम् रथस्थम् रावणम् सङ्ख्ये ददर्श मनुजाधिपः तमालोक्य महातेजाः प्रदुद्रावस रावणम् वैरोचनमिव क्रुद्धो विष्णुरभ्युद्यतायुधः शब्दमकरोत्तीव्रम् वज्रनिष्पेषनिष्ठुरम् गिरा गम्भीरया रामो राक्षसेन्द्रमुवाचः तिष्ठ तिष्ठ मम त्वम् हि कृत्वा विप्रियमीदृशम् क्वनु राक्षसशार्दूल गत्वा मोक्षमवाप्स्यसि यदीन्द्रवैवस्वत भास्करान् वा स्वयम्भुवैश्वानर शङ्करान् वा गमिष्यसि त्वम् दशधा दिशो वा तथापि मेनाद्य गतो विमोक्ष्यसे यश्चैष शक्त्या निहतस्त्वयाद्य गच्छन् विषादम् सहसाभ्युपेत्य स एष रक्षो गणराजमृत्युः स्वपुत्रपौत्रस्य तवाद्य युद्धे एतेन चाद्यद्भुतदर्शनानि शरैर्जनस्थानकृतालयानि चतुर्दशान्यात्तवरायुधानि रक्षः सहस्राणि निषूदितानि राघवस्य वचः श्रुत्वा राक्षसेन्द्रो महाबलः वायुपुत्रम् महावेगम् वहन्तम् राघवम् रणे रोषेण महताविष्टः पूर्ववैरमनुस्मरन् आजघान शरैर्दीप्तैः कालानलशिखोपमैः राक्षसेनाहवेतस्य ताडितस्यापि सायकैः स्वभावतेजो युक्तः
दृष्ट्वा प्रवकशार्दूलं क्रोधस्य वशमेवान् तस्यापि संक्रम्य रथं सचक्रं साश्वध्वजच्छत्रमहापताकम् ससारथिं साशनिशौलखड्गं रामः प्रतिच्छेदशितैः शराग्रैः अथेन्द्रशत्रुं तरसा जघानबाणेन वज्राशनिसन्निभेन भुजान्तरे व्यूढसुजातरूपे वज्रेण मेरुं भगवानिवेन्द्रः यो वज्रपाताशनिसन्निपातान्यचुक्षुषेणापि चचाल राजा स रामबाणाभिहतो वृषार्तश्च चालचापं च मुमोच वीरः तं विह्वलन्तं प्रसमीक्ष्य रामः समाददे दीप्तमथार्थचन्द्रम् तेनार्कवर्णं सहसा किरीटं चिच्छेदरक्षोऽधिपतेर्महात्मा तन्निर्विशाशीविषसन्निकाशं शान्तार्चिषं सूर्यमिवाप्रकाशम् यतः श्रियं कृत्तकिरीटकूटमुवाच रामो युधि राक्षसेन्द्रम् कृतं त्वया कर्म महत्सु भीमन् हतः प्रवीरश्च कृतस्मयाहम् तस्मात् परिश्रान्त इति व्यवस्य न त्वां शरैर्मृत्युवशं नयामि प्रयाहि जानामि रणार्दितस्त्वं प्रविश्य रात्रिं चरराजलङ्काम् आश्वस्य निर्याहि रथी च धन्वी तदा बलं प्रेक्षसि मे रथस्थः सैव मुक्तो हतदर्पहर्षो निकृष्टचापः सहताश्वसूतः शरार्दितो भग्नमहाकिरीटो विवेशलङ्कां सहसा स्मराजः तस्मिन् प्रविष्टे रजनीचरेन्द्रे महाबले दानवदेव शत्रौ हरीन् विशल्यान् सह लक्ष्मणेन चकार